नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरणं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमा नमामि